श्री हनुमस्तोत्रं विभीषणकृतं। नमो हनुमते तुभ्यं नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामास्याय च ते नमः। नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदाहनार्दाय हेलसागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणस्य कुलच्छेदकारिणे ते नमो नमः। मेघनादमखध्वंसकारिणे ते नमो नमः। अशोकवनविध्वंसकारिणे भयहारिणे वायुपुत्राय वीराय ह्याकाशोदरगामिने वनपालाशिरश्छेदलङ्काप्रसादभञ्जिने ज्वलत्कनकवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयधात्रे च रामदूताय ते नमः। अक्षस्यावधकर्ते च ब्रह्मपाशनिवारिणे लक्ष्मणाङ्गमहाशक्तिघातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय च ते नमः। रुक्षवानरवीरोघ प्राणदाय नमो नमः। परसैन्यबलघ्नाय शास्त्रस्त्रघ्नाय ते नमः। विषघ्नाय द्विषघ्नाय ज्वरघ्नाय च ते नमः। महाभयरिपुघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयः पाषाणतरणकारणाय नमो नमः। बालार्कमण्डलग्रासकारिणे भवतारिणे नखायुधाय भीमाय दन्तायुधधराय च रुपमाय विनाशाय रामाज्ञालोकरक्षिणे प्रतिग्रामस्थितायाथ रक्षोभूतपदार्थिने करालशैलशस्त्राय ध्रुमशस्त्राय ते नमः। बालैकब्रह्मचर्याय रुद्रमूर्तिधराय च विहङ्गाय सर्वाय वज्रदेहाय ते नमः। कौपीनवासने तुभ्यं रामभक्तिरताय च दक्षिणासभास्कराय शतचन्द्रोदयात्मने कृच्छाक्षतव्यधग्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्रामसङ्ख्ये सञ्जयधारिणे भक्तान्तदिव्यवादेषु सङ्ग्रामे जयदायिने किल्किलाबुभुकोच्चार घोरशब्दकराय च सर्पाग्निव्याधिसंस्तम्भकारिणे वनचारिणे सदा वनफलाहार संतृप्ताय विशेषतः महान्नवशिलाबद्धसेतुबन्धाय ते नमः। वादे विवादे सङ्ग्रामे भये घोरे महावने सिंहव्याघ्रदिचोरेभ्यः स्तोत्रपाठाद्भयं नहि दिव्ये भूतभयो व्याधो विषेस्तावरजङ्गमे राजशस्त्रभये चोग्रे तदा ग्रहभयेषु च जले सर्वे महावृष्टौ दुर्भिक्षे प्राणसम्प्लवे पठे स्तोत्रं प्रमुच्येत भयेभ्यः सर्वतो नरः तस्य क्वापि भयं नास्ति हनुमानस्तव पाठतः सर्वदा वै त्रिकालं च पठनीयमिदं स्तवं सर्वान् कामान् वाप्नोति नात्र कार्यविचारणा। विभीषणकृतं स्तोत्रं तार्क्ष्येण समुदीरितं ये पठिष्यन्ति भक्त्या वै सिद्धयस्तस्करे स्थिताः इति श्रीसुदर्शनसंहितायां विभीषणगरुडसंवादे विभीषणप्रोक्त हनुमस्तोत्रम्।